कपयः इति अस्मिन् संस्कृतप्रथमप्रवेशः भागः इति तत्र संस्कृतप्रथमभागः इति कश्चित् पाठः वर्तते अस्मिन् पुस्तके कपयः इति लघुपाठः एव। अस्तु आरभामि। किञ्चित् वाक्यस्य शब्दानां ज्ञानं भवति, अस्माकं शब्दरूपाणां परिचयः भवति इति वदिष्यामः। कः पठितुमिच्छति? जय महोदय। आं महोदय। कपयः वनेषु वसन्ति, ते वृक्षमारोहन्ति, वृक्षे भय अवरोहन्ति च, ते वृक्षात् वृक्षमुपतन्ति। क्षम्यताम्। कपयः वनेषु वसन्ति, ते वृक्षम् आरोहन्ति। महोदय, एकः प्रश्नमस्ति। कपयः वनेषु वसन्ति सम्यक् अस्ति किम्? कपयः तु एकं वने वसन्ति। वने वसन्ति वा कपयः वनेषु वसन्ति? सम्यक् वने एव वसन्ति, परन्तु एतत् सामान्यतः उच्यते कपि इति जातिः वनेषु वसन्ति। यथा व्याघ्राः वनेषु वसन्ति, जन्तवः वनेषु, क्रूरजन्तवः वनेषु वसन्ति इति सामान्यवाक्यं, सामान्यविचारः। अनन्तरं ते वृक्षम् आरोहन्ति। अत्र प्रश्नः अस्ति शब्दानां विषये। व्हाट इज द मीनिंग? कपयः वनेषु वसन्ति। Monkey lives in the forests. अनन्तरं ते वृक्षमारोहन्ति, वृक्षे भय अवरोहन्ति च, they abode अवरोहन्ति, आरोहन्ति, अवरोहन्ति। आरोहन्ति इत्युक्ते climb and descend from the trees. उपरि गच्छति, उपरि गच्छन्ति, अवरोहन्ति इति अधः गच्छति। अधः गच्छति, उपरि गच्छति। ते वृक्षात् वृक्षम् उत्पतन्ति। उत्पतन्ति, कूदन्ति, उत्पतन्ति, कूदन्ति, not कूदन्ति, वृक्षात् वृक्षम् bouncing, bounce. उत्पतन्ति अत्र पश्यन्तु, उत्पतन्ति अत्र अस्मिन् वाक्ये ते वृक्षात् वृक्षम् उत्पतन्ति। अस्मिन् वाक्ये क्रियापदं किम् अस्ति? उत्पतन्ति। कर्तृपदं ते। कर्मपदं वृक्षात्
कर्मपदं किम्? वृक्षम् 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 इति द्वितीया विभक्तौ तत् कर्मपदं। ते वृक्षात् वृक्षम् उत्पत्तन्ति। तो इदानीं वृक्षात् इति पञ्चमे विभक्त्यन्तरूपं किम् अस्ति? कीदृशं पदम् अत्र? कर्मपदं तु नास्ति, कर्तृपदं नास्ति, तदा किं भवति तत्? वृक्षात् इति किं भवति? कारकं किम्? कस्मात् कस्मात् अपादानं वृक्षात् means from the tree, from tree to tree वृक्षम् उत्पतन्ति। इदानीं वृक्षात् इति पदम् आवश्यकं तु नास्ति अत्र। ते वृक्षम् उत्पतन्ति इत्यपि भवितुमर्हति। वृक्षम् अत्र कथनकाले वृक्षात् इति कथितमस्ति, परन्तु उत्पतन्ति इत्यस्य प्रयोगे, क्रियापदस्य प्रयोगे मुख्यं तु कर्मपदम् अस्ति। वृक्षम् इति कर्मपदं। किमर्थम्? उत्पतन्ति इति सकर्मक धातुः पतति। वृक्षम् उत्पतन्ति, वृक्षात् वृक्षम् उत्पतन्ति। यथा द्वीपात् द्वीपं गच्छति नौका, तथा कपयः वृक्षात् वृक्षम् उत्पतन्ति। अत्र उत्पतन्ति पश्यतु। उत्पतन्ति इत्युक्ते बाउन्स् इति आङ्ग्लभाषायाम् इति चिन्तयामः तदा प्रायेण सकर्मक इति चिन्तनं न भवति, परन्तु अत्र संस्कृतभाषायाम् उत्पतन्ति अथवा पतन्ति अपि सकर्मकक्रियापदं भवति। यथा पर्णं पतति इति अस्ति, पर्णं पतति, अथवा कन्दुकः पतति। तो कन्दुकः पतति इत्युक्ते कुत्र पतति? भूमौ पतति। भूमौ पतति इति सामान्यतः उच्यते, परन्तु तत् कर्मपदमस्ति किं भूमौ? नास्ति। तदा किम् अस्ति तत्? कारकं किम्? अधिकरणं। विभक्तिः का? सप्तमी। सप्तमी। तदा अधिकरणम्। अधिकरणं कदा भवति? तो इदानीं वदामः नौका जले तरति। नौका जले तरति। तत्र जले इति सप्तमी विभक्त्यन्तपदं किं सूचयति? यथा बालकः आसने उपविशति, तदा आसने उपविशति क्रियापदम् अस्ति। उपविशति क्रिया का अस्ति? उपवेशनम्। उपवेशनम् इत्युक्ते द सिटिंग, द एक्शन ऑफ सिटिंग इज द क्रिया। एंड आसने इत्युक्ते किं सूचयति? अधिकरणं, लोकेटिव विभक्ति। What does that mean? Kriya, yeah, Kumari Bhagini, what does that mean? Sthana kala. Sthanam sucheti. Sthanam of what? Upavishati. Kriya. Sthanam of kriya. Kriya sambandha asti. Yes, kriya sambandha. That means kriya is happening in that location, or सः तत् अधिकरणम् अस्ति क्रियायाः इत्युक्ते आधारः, स्थानम् अथवा आधारः. It's a support, or it is the location of the action happening. So upaveshana kriya, action of sitting, is happening in the asanam.
or that asana is supporting that kriya. So jale nauka tarati. So it is bhume patati. bhumau, Bhume patati. not bhume, bhumau. This is saptami. Bhumau patati, if we say that the falling action is it happening in the bhumi? Or kanduka. Kandukah bhumau patati, like this we say generally, but actually patati, though we say that, sometimes we find that usage also, but mostly we find it with the sakarmaka, karma padam, like kanduka bhumim patati. That, like in English when we say the ball falls to the ground, not in the ground. The ball falls to the ground. Now when we say to on the ground, ball falls on the ground or through the on the ground is also, but it's something is approaching it, it is falling to it. Yeah. So the destination like gacchati, when you say gacchati, gam dhatu we know, vayam janimah gam dhatu api sakarmaka dhatuh iti karanat eva karma padam avashyakam. Balika shalam gacchati. So when we say shalam gacchati, kimartham vadamah shalam gacchati iti? Shalam pathashalam sa prapnoti. She reaches that school. That's why we are using the karma padam, dvitiya vibhakti on the pathashalam, because she is reaching. So similarly patati also, after the patana kriya, that object is reaching, right? Reaching the destination. So that destination, what is being reached, becomes a karma padam. So that when it's a karma padam, dvitiya vibhakti bhavati tatra prayogah kandukah bhumim patati. तथैव अत्र ते वृक्षात् वृक्षम् उत्पतन्ति. स्वर्गात् नहुषः भूमिं पतति. नहुष महाराजस्य कथां जानन्ति कश्चित्? Anybody? Soumya Bhagini? Mahabharatam. Mahoday. I think he challenged Indra, and he was cursed to go to the ground, and something to do with a snake. It's very much sharp. Sharp, yes. Yeah. Agastya Muni. Agastya Muni. So, तत्र नहुषः स्वर्गात् भूमिं पतति. He can come down through parachute also. Akashat. Akashat. Akashat manushya bhumim patati. What is parachute? You have to make a word now. Okay, we'll form the word later. Agre. Faladi. May I continue with that? Yeah, continue. Falani bhakshayanti tesham langulani dirghani santi.
So phalani bhakshayanti would mean they eat fruits. Their tails are long. Langulani, puchani. Tesham dehasya varnah bhumah mukhasya tu raktah. Their body is grey color and their face red color. Te kadachit nagaram gachanti guhana upari upavishanti. So kadachit, sometimes they go to the village and they go on top of the houses and sit on top of the houses. Apanan gatva phalani modakani cha chorayanti. So apanan would be stores. Gatva, they go to the sometimes they go to the stores. Phalani modakani. So phalani would be fruits and modak would be cakes. Sweets, cakes. Sweets. They steal. Vegem dhavanti. They run very fast. Apanikah tan anudhavanti. The storekeeper or the shopkeeper follows them, like runs after them. Kapayastu Vakshan Ruhani va Arohanti. The monkeys they climb the trees and Grahani va, or the homes. Grahani va arohanti. All their houses. Apanikah Popat Lostam. The shopkeeper. Popat. Would that be stones? Lostam. Where is the next? Lostam. What is lostam? Samalostasma kanchana. Stones? Rocks? Namaste Vasmati Samalostasma kanchana. Bhagavad Gita. समदुःख सुख स्वस्थ समलोष्टाश्म कांचनः तुल्य प्रिय प्रियास वीरस तुल्य निंदात्म संस्थिति. They treat a piece of metal and gold as the same.
सो अत्र अर्थः दीयते लोष्ट इत्युक्ते मृत्पिण्डम् इति मृत्पिण्ड इत्युक्ते इट्स् अ लम्प ऑफ मड आपणिकः कोपात् लोष्टं क्षिपति तो किमर्थं क्षिपति सः he throws at किमर्थं क्षिपति लोष्टं किमर्थं क्षिपति कोपात् किमर्थं केन कारणेन कोपः किमर्थम् आगच्छति वस्तूनि कृपयः चोरयन्ति चोरयन्ति फलानि च चोरयन्ति फलानि मोदकानि चोरयन्ति आपणिकः तान् अनुधावति अनुधावति अर्थः धावति अनुधावति तस्मिन् फॉलोइंग फॉलोइंग इत्युक्ते संस्कृतेन अनुधावति कृपयः अनुधावति अनुचरति अनुसरति तेषां पृष्ठतः धावति अनु कपयस्तु आपणिकः कोपात् लोष्टं क्षिपति अनन्तरं कपयः आपणिकं वीक्षय चेष्टां कुर्वन्ति वीक्ष्य कपयः आपणिकं वीक्ष्य पश्यति वीक्ष्य कथं पश्यतु अत्र पदच्छेदनं कथमस्ति अत्र वीक्ष्य तस्मिन् उपसर्गः वि उपसर्ग ईक्ष ईक्षणम् वीक्ष कीदृशम् अत्र पदरूपं कृदन्तं ल्यबन्त महोदय लेबन्त किमर्थं लेबन्त किमर्थं लेबन्तोऽयं किमर्थं लेप् प्रत्यय उपसर्गान्त उपसर्गान्त नास्ति चेत् किं भवति त्वान्त त्वान्तरूपं कथं भवति दृष्ट्वा ईक्ष अस्ति दृश् नास्ति ईक्ष धातु ईक्षित्वा अत्र वि उपसर्गः अस्ति वीक्ष वीक्ष चेष्टां कुर्वन्ति चेष्टाम् इत्युक्ते पुनः क्रियां कुर्वन्ति तथैव अनुकरणं कुर्वन्ति इति चेष्टा इत्युक्ते क्रिया चेष्टते चेष्टा इस् नाट् मिस्चिफ् महोदय मिस्चिफ् इति नास्ति अत्र अर्थः तत् संस्कृते तथा नास्ति चेष्टा विकृत इति नास्ति चेष्टते चेष्टते इत्युक्ते क्रियामेव more like imitate whatever he is doing they are doing. अत्र कपयः इमिटेट् अनुकुर्वन्ति परन्तु चेष्टा इत्युक्ते अर्थः तत्र कार्यमेव किमपि कार्यं कुर्वन्ति यथा मराठीभाषा हालचाल किन्तु चलनं कम्पनं किमपि अङ्गं नक्कल is different. Here it is nakkal is anukaranam. Anukurvan. Chesta is just किमपि कार्यं कुर्वन्ति कम्पयन्ति अङ्गानि कम्पयन्ति इति सो अत्र भगवान् परब्रह्म अपि
चेष्टामेव कुरुते सर्वदा। चेष्टां कुरुते इत्युक्ते किं? स कार्यं कुरुते। अस्य सर्वं जगत् भगवतः चेष्टा इत्युक्ते तस्य कार्यम् इति। इस् नाट् इस् मिस्चीफ्। तदा वयं हसामः, we laugh, कपिः वानरः शाखामृगः इति पर्यायपदानि। कपिः पदस्य पर्यायपदानि कानि भवन्ति? कपि, वानर, synonym. कपिः वानरः इति शाखामृगः इति पर्यायपदानि। सो अत्र कपिः पदस्य कपिः काल्ड एज वानरः, शाखामृगः। So we can also किञ्चित् चर्चां कर्तुं प्रभवामः। अस्य पदानाम् अर्थः कः, निष्पत्तिः कथम् इति। कपिः इदानीं मंकी इत्युक्ते किमर्थं तत् पदम् आगतं? मंकी किमर्थम् उच्यते? Why is a monkey called monkey? I don't know. There may be some etymology behind it. I don't know. अत्र कपिः अत्र किमर्थम् उच्यते? कपिः वानरः इत्युक्ते किं? शाखामृगः इत्युक्ते किम्? I am vruksham. So that the other thing, like here we are looking at the meaning of these words. Like Suresh Mahodaya is going to translate from some story from Telugu and read it in one of our sessions later. So we can also try some different things, like you can, for example, you can explain the meaning of your name. For example, if somebody is interested, you can do it. Try to find out the etymology of your name. For example, what is the meaning of Lakshmi Kanta? What is the meaning of Jaya? Like this. So you can explain that. Study it first. No need to right now jump it. Some are easy. But if you study, look at the dictionary or even Google it or whatever. Try to study more some background context about those formation of those words. Then you can talk about it in Sanskrit. 3-4 sentences. Vanara means vane asati. And shakha mruga means shakha arvati arga asati. Vrikshe asati. शाखायां शाखासु मृगः नो इदानीं मृगः इत्यपि शब्दस्य मृगेति मार्गयति अथवा मृगयति तस्य अर्थः कः? मृग इति धातुः अस्ति, मार्गः इति वदामः। मार्गः, so we know the road, मार्ग इति वदामः सामान्यतः। वीथिः मार्गः, मार्गः इति किमर्थम् उच्यते? What is the reason behind it calling it marga? Marga is mruganam or marganam means anveshanam. It leads us to somewhere. It's actually searching, marganam. यथा सीतायाः मार्गणं करोति रामः। यदा सीता अपहरणं जातं तदा सीतायाः
वने मार्गणं करोति रामः. मार्गणं मीन्स् अन्वेषणं करोति इति मार्ग इति शब्दस्य अर्थः. अत्र मृगः अपि अत्र वने वसति. सः अपि इतस्ततः गच्छति, किमपि आहारम् अन्विष्यति, किमपि अन्विष्यति मृगः. अत्र शाखामृगः. अनन्तरं मृगः इति सामान्य पदं भवति. सामान्यतः यः जन्तुः अस्ति, पशुः अस्ति, मृगः एव इति वदामः. शाखामृगः शाखासु वसति इति. शाखासु प्रायेण शाखासु एव सः सर्वदा तत्र तस्य वसतिः इति शाखामृगः. वानरः इत्युक्ते किम्? वानर, हाउ टू डिवाइड इट? तुम्हारे भाई वने अस्ति चेत् वानरः. तथा किमपि कर्तुं शक्यते, परन्तु सुलभम् अस्ति वा प्लस् नरः. वा प्लस् नरः. नरः इति शब्दं जानीमः. नरः इति पदं मनुष्यः इति. वानरः मनुष्यः नास्ति, काचित् भिन्ना. अन्ये वानर एव अन्या जातिः. नरजातिः नास्ति, मनुष्यजातिः नास्ति, अन्या जातिः अस्ति इति वानरः. इति वानर इति actually vanara is like not a monkey. So here generally like Amarakosha, Vyolakapi, Vana, Shakama, it's all the same. So these are synonyms. Remember, synonyms are not same, right? They don't actually mean the same thing. When you look at this synonyms in this thesaurus.com, or the actual book, they give the list of the words which are similar to each other. They are not same. So we also need to remember. So over a period of time, so they all just we all use like they are all the same thing. If you go back, dig back a little deep and look at the history or literature and everywhere, they are different. Vanara, when we say this, Sugrivaha Vanaraha, Hanuman Vanara Asit, Vanara Jatihi. Vanara is not monkey. Vanara was like a specific, different species was there. If you study like Ramayanam from the historical or itihas point of view, also not only Katha. And then this research has happened. A lot of research happened. This Vanara found it's a different species which existed that time in that area. Vanara, not actually looking monkey like that today. What do you say? They are related, but it's a different, like maybe in the evolution step, it could have been a different stage there, a different space, like apes. Vanara. And then Shakha Mruga iti vadama. Shakha Mruga, okay. Samanyatah Kapihi iti prayoga bhavati. But anything else can be also Shakha Mruga. Whatever lives in the Shakha. Shakha su yat vasati sa Shakha Mruga bhavati. So it could be any other like panda or some other Shakha Mruga. Even the bears, some bears also live in Shakha. They can be also called Shakha Mruga. Anantara Kapihi. Kapihi basically means tree dwellers, right? Tree dwellers, Shakha Mruga. Mruga, Pashu. Then the Kapihi. Kapihi nirvachanam sundaram asti. Yatha kam pibati iti Kapihi. Kam pibati. Yatha प्रायः अस्माकं विष्णु सहस्रनाम स्तोत्र पूर्वम् आगतमस्ति नाम कपिः इति. तत्र कं पिबति. कं पिबति इत्युक्ते किं करोति? विष्णु सहस्रनाम किं कं ते बहूनां पदानाम् इदानीं पठनं जातं. तत्र
कम् इत्युक्ते किं ककारः कस्य वाचकः भवति क ज्ञानं सूर्य जलम हाँ जलमिति एकः अर्थः सम्यक् जलम् इति अर्थः तत् पिबति अथवा कम् इत्युक्ते आनन्दः इति अर्थः अस्ति आनन्दः आनन्दं पिबति इति अर्थः एकः आनन्दं पिबति इत्युक्ते आनन्दम् अनुभवति इति अर्थः कपिः अयं वानरः मृगः सर्वदा आनन्दमयः भवति आनन्दे एव सः आनन्दम् अनुभवति इति एकः अर्थः अतः कपि चलने कम्पते तथापि अर्थः कपि कपि इत्युक्ते कम्पते कम्पते तस्य मूलधातुः कपि कम्पते इति गमनं महोदय कम्पनं सर्वदा चलने एव भवति तस्य सर्वदा तस्य चलनात्मक व्यवहारः भवति एकस्मिन् स्थाने न तिष्ठति इति कपिः अन्येपि शब्दाः सन्ति यथा अत्र कपयः वनेषु इति उक्तं कपयः वनेषु वसन्ति वनेषु इत्युक्ते किं वनेषु वसन्ति इति कृत्वा अन्यः एकः पदं भवति वनौकसः इति वनौकाः वनौका इति एकवचनं वनौकस् इति प्रातिपदिकं यथा मनस् अस्ति तथा वनौकस् कस् इत्युक्ते वासः गृहम् इति अर्थः वनौकस् इत्युक्ते वने औक वसति इति वने वसति इति वनौकाः वने वसति इति वनौकस् इति वने ये वसन्ति सर्वे वनौकाः वनौकसः एव भवन्ति परन्तु यथा शाखामृगः वानरः इति प्रसिद्धार्थे कपीनामेव भवति तथैव वनौकसः इत्युक्ते कपीनामेव प्रसिद्धार्थः वर्तते वनौकसः अनन्तरं प्रायः एतत् श्रुतमस्ति पूर्वं पदं दिवौकसः इति दिवौकसः इति श्रुतं पूर्वं व्हाट् इस् दिवौकसः दिवौकाः दिवि भवन्ति इति दिवौकसः दिवि इत्युक्ते दिगन्तकः स्वर्गे स्वर्गे भवन्ति स्वर्गे वासः येषां ते दिवौकसः इत्युक्ते देवाः अमराः दिवौकसः लेफ्ट कुमार महोदय लेफ्ट ओके कुमार महोदय अस्ति हाँ अस्ति तर्हि कृपया पठतु एतत् श्लोकम् अञ्जनानन्दनं वीरं जानकी शोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्का भयङ्करम् विवृणोतु अर्थम् अञ्जनानन्दनं तस्य अर्थः संस्कृतेन अञ्जनानन्दनम् अंजनायाः पुत्रम् नन्दनम् इत्युक्ते किम् नन्दनं यः तस्य प्रियः नन्दयति अथवा आनन्दं ददाति अञ्जनायां
अञ्जनयाः आनन्दं ददाति इति। अनन्तरम् अञ्जनायै आनन्दं ददाति। वीरं वीरम् is वीरः brave right. वीरः पराक्रमी अस्ति। पराक्रमी जानकी शोकनाशनम् the destroyer of Janaki. तत् संस्कृतेन वाक्यं रचयतु। जानक्याः जानक्याः किं करोति? जानक्याः किं करोति? जानक्याः शोकं नाशनं करोति। सम्यक्। जानक्याः शोकं नाशनं करोति अथवा शोकं नाशयति। सम्यक्। अनन्तरं कपीशमक्षहन्तारम् अत्र पदद्वयं कपीशम् अक्षहन्तारम् कपीशं जानीमः। कपीशम् इत्युक्ते कपीशं द्वितीया विभक्ति कपीशं कपीयाः ईशं कपीनाम् ईशम् ईशम् इत्युक्ते मुख्यं। यथा वानरयूथमुख्यं तथा कपीशम्। अक्षहन्तारम् न जानामि तस्य कस्य विशेषणं वसुमती भगिनी? अक्षहन्तारम्। हननं राक्षसानां हननं कृतवान्। सौम्या भगिनी रामायणं। न जानामि महोदय। अक्षहन्तारम् अत्र अर्थः तु ज्ञायते किल? अक्षहन्तारं कंसहन्तारं रावणहन्तारम् इति पदं भवति चेत् अर्थः कः भवति? मारयति। रावणहन्तारम् इत्युक्ते किम्? अस्य पदं तु द्वितीया विभक्तौ अस्ति। प्रथमा विभक्तिः भवति यथा हन्ता हन्ता एव। रावणहन्ता रावणहन्ता इत्युक्ते the killing of Ravana. no hanta death महोदय। no hanta यथा दाता अस्ति। दाता हन्ता किलर् कर्ता अस्ति। कर्ता दाता किलर्। अत्र मूलपदमस्ति हन्तृ दातृ कर्तृ हन्तृ हन धातु हन्तृ। हन्ता यथा दातारं भवति हन्तारं कर्तारं। रावणहन्ता इत्युक्ते रामः यः रावणं हन्ति रावणस्य हननं करोति इति रावणहन्ता। अत्र अक्षहन्ता इत्युक्ते कः? कस्य हननं भवति अत्र? रावणहन्ता तत्र रावणस्य हननम्। अक्षहन्ता इत्युक्ते कस्य हननम्? अक्षय कुमार। अत्र अक्षहन्ता इत्युक्ते अक्षस्य हननम्। अक्षकुमार अक्ष नाट् अक्षय अक्ष। हू इस् अक्ष? रावणस्य पुत्रः अक्ष। अक्षस्य हन्ता कः हन्ता अक्षस्य हन्ता? हनुमान्।
हनुमान ओके वंदे लंका भयंकरम लंका भयंकरम तस्य अर्थः लक्ष्मीकांत महोदय लंका भयंकरम तस्य अर्थः कः कुमारी भगिनी लङ्कायां भयङ्करं सः लङ्कस्य नाशनं करोति लङ्कायाः हा भयङ्करं लङ्कायाः इत्युक्ते लङ्कायाः कृते भयङ्करः तं भयं करोति इति भयङ्करः तं वन्दे इति अर्थः सो अत्र कुमार महोदय अत्र अस्मिन् वाक्ये श्लोके कर्तृपदं किम् अस्ति न कर्तृपदं क्रियापदं किम् क्रियापदं वन्दे वन्दे तर्हि कर्तृपदम् अहं वन्दे aham is not there but it's obvious because it's vande aham vande prathama purushe ekavachanam vande iti so tarhi adya viramamah